ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवतीम् अष्टादशाध्यायिनी अम्ब त्वामनुसन्दतामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु व्यासविशालबुद्धे फुल्लारविन्दाय तपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला कान्तारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरननति कैवर्तककेशवः पाराशर्यवचः सरोजममलं गीतातकन्तोत्कटं नानाख्यानककेसरं हरिकथा लंबोदना बोधितं लोके सज्जन षट्पतैरहरहः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसी न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यः ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। ॐ ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डवा पुत्रा आचार्य महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुन ससायु भीमार्जुन समायुधि युयुधानो विराष्टश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कन्तिभोजश्च शौभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व सर्व एव महारथाः अस्मान् तु विशिष्टा ये तान्तिबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रिवीमि ब्रिवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव सौमस्तस्तिस्तथैव च
अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्वितमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्म भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजन तस्य संयञ्जन हर्षं कुरु वृद्धपितामहः सिंहनादं सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च बेर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभव ततः श्वेतैर्यैर्युक्ते महति स्यन्देन स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सगवेदश्च सुघोष सुघोष मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टुघ्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहुः शङ्कादद्मु पृथक् पृथक् सघोषोदार्द्रराष्ट्राणां हृदयानि व्यतारय नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा दार्द्राष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यमिदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत या मेच्युत यावदेवा निरीक्षेऽहं यावदेवान्निरीक्षेऽहं योद्धुकामानवास्थितान् कैमया सह योद्व्यमस् योवद्मिस् योव योद्व्य योद्व्यमिस् व्यस्मिन् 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 अर व्यस्मिन्नर रणसमुद्यमे व्योद्यम्यस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ये तेऽत्र समागताः दाद्राष्ट्रसु सुदुर्बुद्युद्धे प्रियसिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा ततोत्तमं भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र तत्र पश्यास्थितान् पार्थः पितॄन्नत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निमब्रवीत् दृष्ट्वे अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सिद्धिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते स्रंस्तवे हस्तात् त्यक्त्वैश्च
परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च तयि मे तयि मेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यपितरः पुत्राः तथैव स पितामहाः मातुल्या श्वशुरा पौत्राः शाला शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य दाद्रराष्ट्रान्नः का प्रीतिस्त्वा स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वै हत्वैतानाततायिनः तस्मान्नार्ह वयं हन्तुं दार्द्रराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखी न स्याम माधव यद्यप्येते न पश्यन्ति लोभोपगत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापात् पापात् अस्मान्निवर्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ते कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नः कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनु शुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता व्ययं यथा यत्राज्यत्सुखलोभेन हन्तुं व्यजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः दाद्रराष्ट्ररणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अथ अथ श्री ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगं। संजय उवाच तं तथा कृपयाविष्टम् अश्रु अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वा कश्मलमिदं विषमे समुपस्थितम् जुष्टमव जुष्टमस्वर्ग्यम् अकीर्तिर्करमर्जुन। श्री क्लैब्दं मास्मगम पार्थ नैतत्त्वय्यु नैतत् नैतद्वैयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च
मधुसूदन इषुभिप्रतियोत्स्यामि पूजार्हा वरिसूदन अर्जुन गृहु गुरुनहत्वा हि महानुभावान् चेयो भोक्तं भक्ष्यमपीह हत्वार्थकाममास्तु काममास्तु गुरुनिहैव भुञ्जीय भोगारुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न विषामस्तेव स्थिताः प्रमुखे दार्धराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढ चेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यतेऽहं शोषि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद् ममापनुद् ममापानुद्यच्छ தியாத न हि நீங்களா प्रश्यामि मम your face is not looking madam. ओहो now Correct now sure it's okay now. Start okay continue. ओहो न हि न हि प्रपश्यामि ममापनु ममापनुद्यात न न हि पश्यामि ममापनुद्यात् यश्चोकमुच्छोषणामिन्द्रियाणाम् अवाप्य भूमा वसपत्न मृद्धं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोश्चत्वं प्रज्ञावातांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखता आगमापीयिनो नित्याः तां स्थितः भारत यं हि न व्यतयन्त्येते पुरुषं पुरुषर्भव समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्यवस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्य भारत ययेनौ वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमानो अन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थक् कं गायति हन्तिकम्
वासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णान् यन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदन्यत्यापः न शोषयति मारुतः अच्छेद्यो अच्छेद्यो यमदोह्योह्यम् अक्लेद्योषोऽस्य एव च नित्यः सर्वगतस्तानुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयं विकार्योऽयमुच्यते तस्मादेवौ विदित्वैनं नानुशोचितमर्हसि अतच्चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युध्रुवं जन्म मृतस्य च तस्मादपरिगृह् परिहायेते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचार्यवत् पश्यति कश्चिद्देनम् आचार्यवद्वति तथैव चान्यः आचार्यवच्चैनमन्यः मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् उहुराग आचार्यवत् पश्यति कश्चिदेनम् आचार्यवद् वदति तथैव चान्यः आचार्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकं न विकम्पितुम् अर्हसि धर्माद्यादि युद्धाच्चेन्योन्य क्षत्रियवस्य न विद्यते यत्रिच्छाचोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अतच्छेत्त्वामिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्यवसां सम्भाविस्तस्य च कीर्तिः मरणादतिरिच्यते भयाद्रनातृपतु परतं मंस्यन्ते त्वां भयाद्राणां तु परतं मंस्यते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाप्य वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्द निन्दस्तव सामर्थ्यं ततो दुःखतरन्नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व चैव पापमवाप्स्यसि येषा देहि विगता सांख्ये येषा देविहिता सांख्ये बुद्धियोगे बुद्धिर्योगे त्वमि त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्तं प्राक्ष्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य वर्मस्य
त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् यस् यामिमाम् यामिमां पुष्पितान् वाचं प्रप प्रपतन्यविपश्चितः वेदवातरता पार्थं नान्यतस्तीति वादिनः काम कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुला भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रकृतिचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थाः नियोर्गक्षेम आत्मवान् यावान्नर्थ उदपाने सर्वतः सम्प्लुदोतके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुः भूमो भूमा भूमा ते सङ्कोस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयोः समो भूत्वा समत्वं योगयुज्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ क्रमणाफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलं कर्मजं बुद्धियुक्त्वा हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यथा ते मोहकलिलं बुद्धिर्व्यतिचरिष्यति तथा गन्धसि निवेदं श्रोतव्यस्य च यथा ते मोहकलिलं बुद्धिर्व्यतिचरिष्यति तथा गन्धसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यथा स्यास्यति निश्चला समादावचला बुद्धिः तथा योगमवाप्स्यसि स्थितप्रज्ञस्य का भाषा समाधितस्य केशव स्थितौ चितिविप्रतिपन्नाते यथा स्थास्यति निश्चला समाधावश्चला बुद्धिः तथा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थिततदी किं प्रभाषेत किमासीतौ व्रजेत किम् श्रीभगवानुवाच प्रजाहति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्ततोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितमधिर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेषे तस्य प्रज्ञा प्रतिष्ठिता यदा संग्रहते चायं कूर्माङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः सर्वजरसरूप्यस्य परं दृष्ट्वा निवर्तते
यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमान्तेनि हरन्ति हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि यस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्ते पू सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामक्रोधाभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवैश्चर् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति नास्ति बुद्धिर् नास्ति बुद्धिर्ययुक्तस्य न चायुक्तस्य भावना न च भावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणि हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणामचलप्रतिष्ठम् समुद्रमाप प्रविशन्ति तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमवाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुंसां चरति निःस्पृहः निर्समो निरहङ्कारः स शान्तिमधिगच्छति येषा भागिस्थितः पार्थ नैनां प्राप्य विमुह्यते स्थित्वा स्यात्मन्तकालेऽपि ब्रह्मणि वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीपरमात्मने नमः। अथ तृतीयोऽध्यायः। अथ कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्विकं कर्मणि घोरे मां निजयोजयसि केशव। अर्जुन उवाच व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्ममणारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेवा सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि चातुतिष्ठत्य कर्मकृत्
कार्यते ह्यवशः कर्म सर्वप्रकृति प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम नियम्यारभतेऽर्जुन कर्मेन्द्रिय हि कर्मयोगम् असक्तः असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयत् शरीरयात्रापि च ते न न प्रसिद्ध्येद कर्मणः यज्ञात् कर्मणोऽन्यन्त्र्य लोकोऽयं कर्म बन्धनः ततत्तं कर्म कौन्तेय मुक्तसङ्गः समाचर सगयज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्ये यद्वं येष वोत्तिष्ठ कामधुक् देवान् देवान् पावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्तद्दानप्रदायैभ्योः अभ्योभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते तत्त्वगं पापाः ये पचन्यात्मकारणात् अन्न अन्नाद् अन्नाद्भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवौ विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्ययज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अगायुरीन्द्रियारोमः रामः मोघं पार्थ स जीवति यस्वात् मरतिरेवेस्या मे वेत्स्यात् आत्मतृप्तश्च च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते स्नातः न कृतेन कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर आसक्तो याचरन् कर्म परमाप्नोति पूरुषः कर्म नैव हि संसिद्धिम् आस्थिता जनकातयः लोकसङ्ग्रहमेवापि सम्पश्य कर्तुमर्हसि यद्य यद्यत् आचरति श्रेष्ठस्तत तत्तद्देवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानाववाप्तमवाप्तव्यं वर्त एव स कर्मणि यदि ह्यह्यं न वर्तेयं जातु यतीन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदे उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं सङ्गस्य च कर्ता स्यामुपहन्यामि मा प्रजाः सक्था कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्वितांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् नद्बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनां जोषये सर्वकर्माणि विद्वान् युक्तः
समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहर्मति कर्ताहमिति मन्यते तत्वित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सञ्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो सम्बन्धान् कृष्णविन्न विचालये मयि सर्वाणि कर्माणि सन्न्यस्य सन्न्यस्याध्यात्मचेतसा निराशीर् निर्ममो भूत्वा युध्यस्व विगज्वरः ये मे मदमितन्नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो श्रद्धा श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वत्तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढा विमूढास्था विमूढास्तान् विद्धि विद्धि नष्टान चेतसः सदृशञ्चते स्वस्याः प्रकृते ज्ञानवानपि प्रकृत्यैयान्ति भूतानि निग्रह निग्रहं किं करिष्यति इन्द्रियस्योन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छत् तौ ह्यस्य परिपन्थिनौ श्रेयान् वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्धयेनमिह वैरिणम् धूमेनाव्रियते वह्ने यथा दशोर्मलेन च यतो यतोप्लेप यतो यतोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अयाधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियान् यादौ नियम्य भरतर्षभ पापमानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रिया इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यमानमात्मना जहिशत्रुं महाबाहो कामरूपं दुरासतम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोग नाम द्वितीयोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज ॐ